समिद्युवसे वृषन्नग्ने विश्वान्यर्य आ इळस्पदे समिध्यसे स नो वसून्याभरा संगच्छध्वं संवदध्वं संभो मनांसि जानताम् देवा भागं यथा पूर्वे संजानाना उपासते समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषाम् समानं मन्त्रमभिमन्त्रयेव समानेन वो हविषा आजुहोमि समानी व आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा आवस्सु सहासति ॐ शान्ति शान्ति शान्तिः।